शरदिन्दुसुन्दररुचिश्चेतसी शामे गिरां देवी अपहृत्य तमः सन्ततम् अर्थानखिलान् प्रकाशयतु। नमः समेभ्यः। मित्राणि, अधुना वयं साहित्यदर्पणः इत्यस्य ग्रन्थस्य षष्ठपरिच्छेदे विद्यमानेषु अंशेषु अर्थप्रकृतयः इत्यमुं विषयम् आदाय आलोचयामः। बहुषु परीक्षासु अमुं विषयम् आधारीकृत्य प्रश्नाः समायान्ति, अतः वयं ससावधानं विषयम् अमुम् अधिगच्छामः, येन अस्माकं कृते सारल्यं स्यात्। तर्हि पश्यतु, अत्र कारिका वर्तते 64, साक्षात् लिख्यते ग्रन्थकारेण। बीजं विन्दुः पताका च प्रकरी कार्यमेव च अर्थप्रकृतयः पञ्च ज्ञात्वा योज्या यथाविधि। बीजं विन्दुः पताका प्रकरी कार्यम् इति पञ्च अर्थप्रकृतयः भवन्ति। एतत् सर्वं नाम एताः अर्थप्रकृतीः ज्ञात्वा यथाविधि योज्याः भवन्ति। नाटके ग्रन्थकारेण अथवा यः नाटककर्ता भवति तेन नाटककर्त्रा एताः अर्थप्रकृतयः योज्याः भवन्ति, योजनीयाः भवन्ति। तो यहाँ पर जो है कि 5 अर्थ प्रकृति का विचार किया गया है। बीजम, बिंदु, पताका, प्रकरी, कार्य। अभी ये मन में प्रश्न आ रहा है कि अर्थ प्रकृति मतलब क्या है? अर्थ प्रकृति नाम किम? तर्हि उच्यते अर्थ प्रकृतयः प्रयोजन सिद्धि हेतवः। पश्यतु, प्रयोजन सिद्धि हेतवः, पंक्तिः स्मरणीयः। प्रयोजन सिद्धि हेतवः काः? अर्थ प्रकृतयः भवन्ति। तर्हि प्रयोजनस्य सिद्धेः हेतुः अर्थप्रकृतिः वर्तते। तर्हि प्रयोजनसिद्धिहेतुः नाम नाटकस्य यत् प्रयोजनमस्ति तस्य प्रयोजनस्य सिद्धये यः हेतुः भवति सः एव अर्थप्रकृतिः इति उच्यते। तर्हि अर्थप्रकृतयः प्रयोजनसिद्धिहेतवः इति नाट्यशास्त्रस्य उक्ति वर्तते। विश्वनाथेन अपि अत्र ग्रन्थे लिखितं वर्तते। पश्यतु, प्रयोजनसिद्धिहेतवः इति परीक्षायां प्रश्नः आगच्छति। प्रयोजनसिद्धिहेतवः इत्यनेन सम्बद्धः अस्ति अर्थप्रकृतयः, अर्थोपक्षेपकाः, कार्यावस्थाः, रूपकाणि। तर्हि तत्र उत्तरं भविष्यति अर्थप्रकृतयः इति। प्रयोजनसिद्धिहेतवः भवन्ति। तत्र इदानीम् एकैकाम् अर्थप्रकृतिं व्याख्याति अत्र ग्रन्थकारः। प्रथमं तत्र बीजम् इति। तर्हि बीजम् इत्यस्य कः अर्थः? बीजस्य लक्षणं किं? तत्र उच्यते अल्पमात्रं समुदिष्टं बहुधा यत् विसर्पति फलस्य प्रधानो हेतुः बीजं तद् अभिधीयते। फलस्य प्रथमो हेतुः, प्रथमः हेतुः। इदानीं फलं नाम प्रयोजनं यत् अस्ति नाटकस्य फलं, तस्य फलस्य प्रथमः हेतुः। परीक्षायां प्रश्नः आगच्छति, नाटकस्य यत् प्रयोजनम् अथवा प्रयोजनस्य प्रथमः हेतुः अथवा फलस्य प्रथमः हेतुः कः? तर्हि बीजं भवति। पुनः बीजम् अल्पमात्रं समुदिष्टं बहुधा यत् विसर्पति। अल्पमात्रमेव समुदिष्टम् आसीत्, छोटा सा ही विषय था, लेकिन बहुत विस्तृत हो गया। बहुधा यत् विसर्पति। अभी आप देखिए, जैसे हमको पेड़ चाहिए, लेकिन हम क्या करते हैं, एक बीज को बोते हैं तो छोटा सा बीज है, लेकिन अभी ये छोटा सा ही बीज बहुत बड़ा पेड़ हो जाता है। तो विषय का, जैसे नाटक में छोटा सा ही विषय था, वही छोटा सा विषय जो कि पूरे नाटक का प्रधान हेतु है और फल का प्रधान हेतु है, प्रथमः हेतुः भवति, तत् अल्पमात्रमेव, स्वरूपं तु लघु आसीत्, परन्तु इदानीं बहुधा विसर्पितं। तर्हि अल्पमात्रं समुदिष्टं बहुधा यत् विसर्पति। यथा बीजं लघु भवति परन्तु कालान्तरे
महान् वृक्षः भवति तदेव बीजं। तर्हि पश्यतु, नाटके अपि तथा कथावस्तुनः कश्चन अंशः आरम्भे लघु एव भवति, परन्तु तस्य फलम् अग्रे बहु पर्यन्तं नाम विस्तृतं भवति। तर्हि अल्पमात्रं समुदिष्टं बहुधा यद् विसर्पति फलस्य प्रथमो हेतुः बीजं तद् अभिधीयते इति लक्षणं वर्तते। यदि वयं पश्यामः तत्र उदाहरणं रत्नावल्यां वत्सराजस्य रत्नावलिप्राप्तिहेतुः दैवानुकूल्यलालितः यौगन्धरायणव्यापारः। दैवानुकूल्यलालितयौगन्धरायणस्य यः व्यापारः आसीत् तस्य सः तु लघुव्यापारः, परन्तु अन्ते तेन कारणेन वत्सराजः रत्नावलीं प्राप्तवान्। तर्हि वस्तुतः लघु एव आसीत्, अल्पमात्रमेव उदिष्टं, परन्तु बहुधा विसर्पितं बीजं तद् अभिधीयते। तत्र द्रौपदी यथा वेणीसंहारे अपि द्रौपदी केशसंयमन हेतु भीमसेन क्रोधोपचितः युधिष्ठिर उत्साहः। भीमस्य क्रोधः युधिष्ठिरस्य उत्साहेन द्रौपद्याः केशसंयमनम् अभवत्। तर्हि लघु एव आसीत् क्रोधः, परन्तु अन्ते महान् युद्धः अभवत्। तेन कारणेन तत्र यत् लघुरूपम् आसीत् वस्तु अग्रे बहुधा विसर्पितम् अभवत्। अभिज्ञानशाकुन्तले अपि वयं पश्यामः, तत्र प्रथम अङ्के दुष्यन्त पुनः शकुन्तल अनयोः यः प्रणयबन्धनम् अस्ति विवाहनिमित्तं तत् मूलकारणम् आश्रमे दर्शनम् उभयोः तत्सर्वं तत्र वर्णितं वर्तते। तर्हि एतावत् पश्यतु, नाटके यदि लघु एव विषयः अग्रे बहु विस्तृतरूपेण वर्ण्यते, बहु विस्तृतरूपेण, तर्हि एतत् लघु यत् अस्ति तत् किं भवति, बीजम् इति अस्माभिः स्वीक्रियते। तदनन्तरं विन्दुः। विन्दुः नाम किम्? तर्हि उच्यते अवान्तरार्थविच्छेदे विन्दुरच्छेदकारणम्। अवान्तरार्थविच्छेदे यदि नाटकस्य यः मुख्यकथावस्तु वर्तते यत् तस्य विच्छेदे सति परिसमाप्तौ सति अविच्छेदकारणम् अच्छेदकारणं न छेदः अच्छेदः अच्छेदस्य कारणं यद्भवति सः विन्दुः इति कथ्यते। इदानीं पश्यतु, अत्र एकः मार्गः अस्ति, अत्र एकः मार्गः अस्ति, मध्ये जलं वर्तते। यदि अहं मध्ये एकं तैलबिन्दुं स्थापयामि तत् क्रमशः क्रमशः अत्रापि आगच्छति अत्रापि आगच्छति, तर्हि उभयोः मार्गयोः मेलनं भवति बिन्दुना, तैलबिन्दुना। तथैव नाटके किं भवति, यत्र अवान्तरार्थस्य विच्छेदः भवति। अत्र अवान्तरार्थः नाम किम्? अवान्तरार्थः नाम प्रासङ्गिककथा। यदि प्रासङ्गिककथायाः समाप्तिः भवति तर्हि तस्मिन् समये विच्छेदे सति अविच्छिन्नता अपेक्षिते। इदानीं रात्रौ नाटकं प्रचलति, रात्रि 2 नाटकं समाप्तम् इति चिन्तयतु, किं दर्शकाः गमिष्यन्ति वा? न। यदि मुख्यकथावस्तुनः परिसमाप्तिः भवति, प्रासङ्गिककथावस्तुनः परिसमाप्तिः भवति, अवान्तरार्थस्य विच्छेदः भवति, तस्मिन् समये समाप्तिप्रसङ्गे सति असमाप्तिहेतुः यः भवति सः एव बिन्दुः इति कथ्यते। मतलब कोई विषय ऐसा था जो कि वहाँ ख़त्म हो गया, छोटा सा विषय था जो कि वहाँ पर परिसमाप्ति हो गई विषय, तो वहाँ पर हमको आगे भी कथा को लेना है, तो ऐसा कोई उक्ति बोलना है पात्र के द्वारा जिससे कथा आगे भी जा सकता है। जैसे आजकल सीरियल में चलता है, ऐसे ही सास बहू की जो लड़ाई चलती है कभी कभी ख़त्म हो जाती है, फिर से शुरू हो जाती है, ऐसे चलता है। तो यहाँ भी नाटक में भी बिंदु की आवश्यकता है जो कि अवान्तरार्थ विच्छेद में अच्छेद कारण बन जाता है। तो उदाहरणं पश्यतु, रत्नावल्याम् अनङ्गपूजा परिसमाप्तौ कथार्थ विच्छेदे सति, यदा रत्नावली नाटके अनङ्गपूजायाः परिसमाप्तौ कथायाः विच्छेदः भवति, नाम समाप्ति भवति, तदानीं पुनः उदयनस्य इन्दोः इव इक्ष्यते उद्वीक्ष्यते इति सागरिका श्रुत्वा सहर्षं कथम् एषः स उदयन नरेन्द्रः इति वदति। तर्हि पश्यतु, तत्र यदा अनङ्गपूजा जाता तदनन्तरं कथायाः परिसमाप्तिः भवति, परन्तु उदयनस्य इन्दोः इव उद्वीक्ष्यते इति उक्तिं श्रुत्वा पुनः सागरिका वदति कथम् एषः स उदयन नरेन्द्रः। तर्हि पश्यतु, यदा कथायाः परिसमाप्तिः भवति प्रासङ्गिककथायाः, तदानीं पुनः कथाम् अग्रे नेतुं
काचित् उक्तिः पात्रैः व्यवह्रियते सा उक्तिः एव बिन्दुः इति अस्माभिः स्वीक्रियते। तत्र अभिज्ञानशाकुन्तलनाटके अपि सखे माधव्य अनाप्तचक्षुः फलोऽसि इत्यादि राजा यः वदति यत् याम् उक्तिं वदति ततः आरभ्य सर्वः खलु कान्तम् इति पर्यन्तं बिन्दु वर्तते। नाम उक्तिद्वारा एव कथायाः अग्रे नयनं भवति। अनन्तरं पताका इति उच्यते। पताका, तर्हि पताका इति पताकायाः स्वरूपं कथं भवति? यथा वयं पताका वदामः तर्हि एवं भवति। पताका एवं किञ्चित् भवति, व्यापी भवति, व्यापी। तर्हि पश्यतु, यथा पताका भवति तथैव कथावस्तु यद्यपि प्रासङ्गिकं वस्तु द्विविधं, कथावस्तु द्विविधं भवति। एकं तु आधिकारिकम् अन्यत् प्रासङ्गिकं। प्रासङ्गिकं नाम किम्? आधिकारिकं नाम किं? मुख्यवस्तु भवति आधिकारिकं, मध्ये मध्ये यदि लघु लघु कथावस्तु भवति तर्हि प्रासङ्गिकम् इति उच्यते। धोनी इति चलचित्रं भवन्तः दृष्टवन्तः। धोनी चलचित्रे धोनी महोदयस्य यत् चरितम् अस्ति तत् आधिकारिकं वर्तते, नायकस्य चरितं वर्तते। परन्तु तत्र लघु लघु कथावस्तु अपि अस्ति। तत्र लव् स्टोरी वर्तते, पुनः समोसा खादनं वर्तते, कस्यचित् नटस्य तत्र भूमिका वर्तते। धोनी महोदयस्य कृते यः हेलिकाप्टर् शॉट् ज्ञापयति तत् तत्र वर्तते। तर्हि तस्य चरितं तत्र प्रासङ्गिकं भवति। तर्हि अत्रापि प्रासङ्गिकं वृत्तं यद् अस्ति, यदि तत् बहु समयपर्यन्तं चलति, व्यापी भवति वृत्तं, तद् पताका इति अभिधीयते। यथा रामचरिते सुग्रीवादेः वेण्यां भीमादेः शाकुन्तले विदूषकस्य चरितं। तत्र रत्नावलीनाटिकायां रामचरिते सुग्रीवादेः, सुग्रीवस्य चरितं पश्यतु। रामायणं रामचरितं तु आधिकारिकं, परन्तु सुग्रीवचरितं प्रासङ्गिकं भवति। किं सुग्रीवः तत्र मुख्यनायकः वा? न, परन्तु सुग्रीवचरितं झटिति समाप्तिः न भवति। आरभ्यते, पुनः बहुकालपर्यन्तं सुग्रीवस्य तत्र चरितम् अस्ति। पुनः तत्र लङ्कागमनं भवति, युद्धं भवति, पुनः अभिषेकः क्रियते। एतत् सर्वं तत्र सुग्रीवस्य वृत्तान्तम् अस्ति। तर्हि यदि प्रासङ्गिकं वस्तु बहु समयपर्यन्तं व्यापी भवति, व्यापकं भवति, बहुत समय तक चलता रहता है प्रासंगिक वृत्त, तो उसको हम पताका कहेंगे। व्यापी प्रासंगिकं वृत्तं पताका इति अभिधीयते। तत्र अभिज्ञानशाकुन्तले अपि विदूषकस्य चरितं, पुनः बेणीसंहारनाटके भीमस्य चरितम्, एतत् सर्वं प्रासङ्गिकं भवति। प्रासङ्गिकं वृत्तं यदि व्यापी वर्तते, व्यापकं भवति, मतलब कहीं शुरू तो होता है लेकिन बहुत समय तक उसका अग्रेसरण होता है, आगे चलता चलता रहता है, तो उसको हम पताका कहेंगे। अनन्तरम् आगच्छति प्रकरी इति। तर्हि अत्र पश्यतु, पताकानायकस्य फलविषये उक्तं। पताकानायकस्य स्यान्न स्वकीयं फलान्तरं गर्भे सन्धौ विमर्शे वा निर्वाहस्तस्य जायते। पुनः अत्र पताकानायकः, इदानीं सुग्रीवचरितमस्ति रामचरिते, वेण्यां भीमचरितं, शाकुन्तलविदूषकचरितं, तत् पताका भवति कथावस्तुनः। परन्तु इदानीं विदूषकः एव तत्र पताकानायकः अस्ति, सुग्रीवः एव पताकानायकः। तर्हि तस्य फलं नास्ति, फलान्तरं किमपि पृथक् फलं नास्ति, तत् फलं मुख्यनायकस्य कृते एव भवति। एते तु सहयोगिनः भवन्ति। आधिकारिककथावस्तुनः उपकरणार्थं प्रासङ्गिककथावस्तुनः आवश्यकता वर्तते। अतः पताकानायकस्य फलं किमपि नास्ति। पुनः पताका कुत्र भवेत्? गर्भे सन्धौ अथवा विमर्शे, गर्भसन्धिमध्ये अथवा विमर्शसन्धिमध्ये अस्य निर्वाहः भवति पताकानायकस्य। यथा सुग्रीवादिः राज्यप्राप्ति, सुग्रीवः भवति प्रासङ्गिककथावस्तुनः नायकः, पताकानायकः अस्ति, परन्तु तस्य फलं कथं? फलान्तरं किमस्ति? राज्यप्राप्तिः। तत्रैव गर्भे अथवा विमर्शे तत्र निर्वाहः भवति। तत्र अभिनवगुप्ताचार्येण उच्यते यत् पताका इति पताकानायकफलं निर्वहणपर्यन्तमपि पताकायाः प्रवृत्तिदर्शनं भवति इति अभिनवगुप्तपादैः उक्तं। तदनन्तरं प्रकरी आगच्छति। प्रासङ्गिकं प्रदेशस्थं चरितं प्रकरीमता। अत्रापि प्रासङ्गिकम् अस्ति कथावस्तु, मुख्यकथावस्तु न, परन्तु प्रदेशस्थं भवति।
किञ्चित् कालपर्यन्तम् एव तत्र दृश्यते, पुनः परिसमाप्ति भवति, एकस्मिन् प्रदेशे एव तस्य दर्शनं भवति, प्रदेशे तिष्ठति इति प्रदेशस्थं। तर्हि प्रदेशस्थं चरितं प्रासङ्गिकम् अपि प्रकरी इति उच्यते। यथा इदानीं पश्यतु रामचरिते कुलपत्यङ्के रावणजटायुसंवादः। तर्हि रावणस्य पुनः जटायु उभयोः संवादः बहुकालपर्यन्तं न गच्छति, झटिति आरभ्यते पुनः झटिति समाप्यते। तर्हि यदि प्रासंगिक वस्तु थोड़े समय में ही खत्म हो जाती है, शुरू तो होता है लेकिन कुछ समय के लिए ही, तो उसको हम प्रकरी कहेंगे। पताका की विपरीत है, पताका में भी प्रासंगिक वस्तु है, प्रकरी में भी प्रासंगिक वस्तु है, लेकिन पताका उसको कहेंगे जो बहुत देर तक चलता रहेगा कथा, लेकिन प्रकरी में क्या होगा, शुरू तो हुआ लेकिन थोड़े समय में खत्म हो गया। जैसे अभी सवरी वृत्तांत है रामायणे सवरी वृत्तांत। रामलक्ष्मणौ गच्छतः आश्रमं प्रति सवरी तत्र वदरिका फलं ददाति, पुनः तत्र सवरी वृत्तान्तं समाप्तम्। एवं नाविकस्य तत्र वृत्तान्तम् अस्ति, अहल्या वृत्तान्तम् अस्ति, सुरसा वृत्तान्तं वर्तते, लघु लघु वृत्तान्तः, लघु लघु वस्तु वर्तते। तर्हि अर्थप्रकृतिः इति तत्रापि अर्थप्रकृतिः भवति, परन्तु प्रासङ्गिकवस्तु अस्ति चेदपि झटिति आरम्भः भवति पुनः समाप्तिः भवति, झटिति दृश्यते पुनः परिसमाप्तिः भवति। प्रदेशस्थं तत् वृत्तं भवति। यदि प्रासङ्गिकं प्रदेशस्थं चरितम् उच्यते तत् प्रकरी इति कथ्यते। प्रकरीनायकस्यापि स्वकीयं फलान्तरं किमपि नास्ति। यथा जटायोः मोक्षप्राप्तिः तत्तु फलम् अस्ति, परन्तु पृथक् फलं किमपि नास्ति, तस्मिन् नाटके एव तस्य फलप्राप्तिः भवति। तदनन्तरम् अन्तिमं वर्तते अर्थप्रकृतिः अन्तिमा या अस्ति, अपेक्षितं तु यत् साध्यम् आरम्भो यन्निबन्धनः समापनं तु यत् सिद्ध्यै तत्कार्यम् इति संगतम् इति सम्मतं। तत्कार्यम् इति सम्मतं, तत्कार्यम् इति उच्यते। किं कार्यम् इति उच्यते? अत्र पश्यतु, अपेक्षितं यत् साध्यम् आरम्भो यन्निबन्धनः। यत् साध्यं भवति, अपेक्षितं भवति, अत्यन्तप्रयोजनं भवति, अपेक्षितं साध्यमपि पुनः आरम्भः, यस्य साध्यस्य सिद्धिनिमित्तं प्रयत्नः अपि भवति, आरम्भः अपि भवति, पुनः लक्ष्यसमाप्तिपर्यन्तं तत्र सर्वेपि संयुक्ताः भवन्ति। निबन्धनः इति यस्य निबन्धनः, पुनः समापनपर्यन्तं यत् सिद्धये सर्वेपि सहयोगिनः भवन्ति, तत् कार्यमिति उच्यते। पश्यतु, कार्यम् अपेक्षितं वर्तते, अति महत्त्वपूर्णम् अस्ति अपेक्षितं। रामचरिते रावणवधः कार्यम् अस्ति, परन्तु रावणवधनिमित्तं तत्र सेतुबन्धनिर्माणम् इति बहूनि कार्याणि भवन्ति। तन्निमित्तं सर्वेपि तत्र नायकाः, पताकानायकाः, प्रकरीनायकाः, अन्ये इतरे नायकाः अपि तत्र सहयोगिनः भवन्ति। तर्हि यत् साध्यम् आरम्भः निबन्धनः समापनं, तन्निमित्तमेव कार्यस्य निमित्तम् एव आरम्भः भवति, प्रयत्नः भवति, नियताप्तिः भवति, तत्सर्वं। तर्हि अत्र समापनं तु यत् सिद्ध्यै तत् कार्यम् इति संगीतम् इति। अभिज्ञानशाकुन्तले अपि पश्यतु, तत्र अन्तिम अङ्के दुष्यन्त पुनः शकुन्तल उभयोः स्थायी मिलनं यत् अस्ति तत् कार्यं सर्वेषां नाम कथावस्तुनः अन्तिमे कार्यं भवति। रावणवध इति रामायणस्य रावणवध एव अन्तिमकार्यमासीत्, परन्तु तन्निमित्तं बहवः प्रयासाः अभूवन्, बहवः नायकाः तत्र संयुक्ताः अभूवन्, बहूनि कार्याणि विहितानि। एवम् अभिज्ञानशाकुन्तले अपि नायकनायिकयोः मेलनं, दुष्यन्तशकुन्तलयोः मेलनार्थं महान् प्रयासः विहितः। तत्र अनसूया, प्रियंवदा, तत्र ऋषिकुमारः सर्वेपि तत्र सन्ति। मध्ये मध्ये धीवरवृत्तान्त आगतम्। एतत् सर्वम् अन्तिमे उभयोः स्थायी मिलनम् अभवत्। तर्हि उभयोः स्थायी मिलनम् एव कार्यम् इति उच्यते। तर्हि कार्यनिमित्तं पताकानायकः, प्रकरीनायकः, पुनः अन्ये नटाः तत्र सहयोगिनः भवन्ति। अतः अत्र उच्यते एतत् एव अपेक्षितं। किम् अपेक्षितं भवति? कार्यम् अपेक्षितं भवति। यत् साध्यं तत् साध्यं तु अस्ति, पुनः तन्निमित्तं यत् सिद्धये यस्य सिद्धिनिमित्तम् आरम्भः, निबन्धनः, समापनं भवति। तर्हि इदानीं कार्यस्य पुनः अवस्थाः सन्ति। अग्रे वयं कार्यावस्थाविषये पठामः। यथा तत्र उक्तमस्ति, अवस्थापञ्चकार्यस्य प्रारब्धस्य फलार्थिभिः आरम्भयत्नप्राप्त्यास्य नियताप्तिफलागम। अन्यस्यां कक्षायाम् एतस्मिन् विषये आलोचयामः। कार्यस्य तत्र 5 अवस्थाः सन्ति।
काः काः अवस्थाः इति। तर्हि अस्तु, अहं चिन्तयामि अर्थप्रकृतिविषये काचित् बुद्धिः प्रसृता स्यात् भवतां मनसि, एषः प्रयासः भवताम् उपकाराय कल्पेत इति मत्वा भवतां सर्वेषां कृते हार्दाः शुभकामनाः वितीर्य विरमामि विस्तरात्। जयतु भारतं, जयतु संस्कृतं। भवन्तः पुनः पुनः पठन्तु। अत्र मूलपुस्तकम् एतदेव अस्ति। यदि शङ्काः भवन्ति, यदि प्रश्नाश्च वर्तन्ते, भवन्तः प्रष्टुमर्हन्ति साक्षात्। बहूनां तत्र अनुरोधः आसीत्, बहवः उक्तवन्तः महोदय भवन्तः यदा पाठयन्ति मध्ये हिन्दीभाषया किञ्चित् वदन्तु, यतोहि तथा नाम संस्कृतं नावगम्यते। तथापि अहं भवतां कृते सूचयामि, भवन्तः भाषां जानन्तु, शिक्षकाः भविष्यन्ति, अतः भवतां मुखे भाषा अवश्यं भवेत्। संस्कृतं वयं संस्कृतेन एव पठितुम् अर्हामः यदि भाषा अस्ति। अतः भवतां मुखे भाषा स्यात्, भवन्तः संस्कृतम् अवगच्छेयुः, यतोहि भवन्तः संस्कृतशिक्षकाः। अस्तु तर्हि मित्राणि, वयं पुनर्मिलामः। जयतु भारतं, जयतु संस्कृतम्।